अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः दयै भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रियः कान्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न तजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे प्रथमाद्वितीयाध्यायस्य प्रथमपादस्य तृतीयम् अधिकरणं विलक्षणत्वाधिकरणम्। अविरोधाध्यायस्य स्मृतिपादान्तर्गतं विलक्षणत्वाधिकरणं तृतीयम्। पूर्वतन अधिकरणद्वयेन सांख्ययोगयोः द्वयोः अपि अनादरणीयत्वमुक्तम्। सांख्यस्मृतिः प्रकृतिकारणत्वमेव उपपादयति, ईश्वरमपि नाङ्गीकरोति। अब्रह्मात्मक प्रकृतिकारणवादः सांख्योक्तः निरस्तः। एवमेव योगाचाराः योगदर्शनं तत्तु यद्यपि ईश्वरस्य स्वीकारः अस्ति, पञ्चविंशतितत्त्वं प्रकृतिः, षड्विंशतितत्त्वम् ईश्वरः। ईश्वरं यथा वेदान्तिनः अङ्गीकुर्वन्ति तथैव अङ्गीकुर्वन्ति चेदपि सांख्यतत्त्ववत् प्रधानोपादानकारणत्वमेव तेऽपि ब्रुवन्ति। ईश्वरं केवलं निमित्तकारणरूपेण अङ्गीकुर्वन्ति। एवञ्च अब्रह्मात्मक उपादानकारणत्व उपपादनात् श्रुतिविरुद्धत्वात् एतेनैव सांख्यतत्त्वस्य निराकरणं यया युक्त्या कृतं तयैव युक्त्या योगः अपि प्रत्युक्तः अनादरणीयः। यथा सांख्यवादः भ्रान्तिमूलकः, तथा योगिनामपि एतन्मतं भ्रान्तिमूलकमेव। भ्रान्तिमूलक अब्रह्मात्मक प्रकृतिकारणवादः एव। अतः तदपि निरस्तम् इत्युक्त्वा इदानीं परमपुरुषस्य
परमात्मनः परं ब्रह्म तत्त्वस्य जगदपेक्षया प्रपंचापेक्षया वैलक्षण्यम् उपपाद्यते अस्मिन् विलक्षणत्वाधिकरणे। परमपुरुषः परं ब्रह्म जीवापेक्षया सर्वथा भिन्नः, प्रकृत्यपेक्षयापि सर्वथा भिन्नः। एतद्वैलक्षण्यं जगत्कारणत्वे अविरोधी न भवति इत्येतदपि अस्मिन् अधिकरणे उपपादयति। न विलक्षणत्वादस्य तथात्वञ्च शब्दात् अभिमानिव्यपदेशस्तु विशेषानुगतिभ्यां दृश्यते तु असदिति चेन्न प्रतिषेधमात्रत्वात् अपीतौ तद्वत्प्रसङ्गादसमञ्जसम् न तु दृष्टान्तभावात् स्वपक्षदोषाच्च तर्काप्रतिष्ठानादपि अन्यथानुमेयमिति चेत् एवमप्यनिर्मोक्षप्रसङ्गः इति अष्टसूत्रात्मकम् इदं न विलक्षणत्वाधिकरणम् अथवा विलक्षणत्वाधिकरणं क्षम्यताम्। तदादौ अस्य अधिकरणस्य पारायणं किं वेदान्तानां जगत्कारणतया प्रधानपरत्वम् उत ब्रह्मपरत्वम् इति संशयः। प्रधानपरत्वमिति पूर्वः पक्षः अज्ञत्वादिना जगतः ब्रह्मविलक्षणत्वेन ब्रह्मकार्यत्वप्रतिपादन असम्भवात् सालक्षण्येन प्रधानकार्यत्वप्रतिपादनपरत्वस्य च संभवात्। राद्धान्तस्तु माक्षिकादिभ्यः क्रिम्यादीनां विलक्षणानाम् उत्पत्तिदर्शनात् ब्रह्मविलक्षणस्य जगतः तत्कार्यत्वं संभवत्येव। सूत्रार्थस्तु अज्ञत्वेन असुखित्वेन च उपलब्धस्यास्य चिदचिन्मिश्रस्य जगतः सर्वज्ञात् हेयप्रत्यनीकान् निरतिशयानन्दात् ब्रह्मणः विलक्षणत्वेन जगतः ब्रह्मकार्यत्वप्रतिपादनं वेदान्तानां न संभवति। तथा त्वं विलक्षणत्वं च शब्दादवगम्यते न केवलं प्रत्यक्षाद्युपलब्ध्या विज्ञानञ्च अनीशया शोचति मुह्यमानः अनीशश्चात्मा बध्यते वो भोक्तृभावादित्यादेः। आपो वा अकामयत यः पृथिव्यब्रवीत् तं पृथिव्यब्रवीत् इत्यादौ पृथिव्यादेरपि ज्ञानकार्यं व्यपदिश्यते। तस्मादविज्ञानञ्च इत्येतत् अन्यपरम् इत्यत उत्तरं पठति। अभिमानिव्यपदेशस्तु विशेषानुगतिभ्यां तु शब्दः चोद्यं व्यावर्तयति। पृथिव्याद्यभिमानिदेवतानाम् अयं व्यपदेशः कुतः अवगम्यते विशेषानुगतिभ्यां। विशेषः विशेषणहन्ता विशेषः विशेषणम्
हन्ताहमिमास्तिस्रो देवताः इति पृथिव्यादेः देवताशब्देन विशेषणं दृश्यते। सर्वाः वै देवता अहगुं श्रेयसि विवदमानाः इति वागादिप्राणपर्यन्तस्य च तथा अनुगतिः अनुप्रवेशः अग्र्यादीनां वागाद्यनुप्रवेशो दृश्यते। अग्निर्वाग्भूत्वा मुखं प्राविशत् आदित्यश्चक्षुर्भूत्वा अक्षिणी प्राविशत् वायुः प्राणो भूत्वा नासिके प्राविशदित्यादौ दृश्यते। तु शब्दः पक्षं व्यावर्तयति माक्षिकादिभ्यः विलक्षणानां कृम्यादीनाम् उत्पत्तिर्दृश्यते। अतः ब्रह्मविलक्षणस्यापि जगतः तत्कार्यत्वं सम्भवति। असदिति चेन्न प्रतिषेधमात्रत्वात्। यदि कार्यस्य कारणात् विलक्षणद्रव्यत्वम् अभ्युपगम्यते तर्हि कारणे कार्यं न सद्भवतीति असत्कार्यवादः अभ्युपगमः स्यात्। तथा सति सर्वं खल्विदं ब्रह्म इति सामानाधिकरण्यव्यपदेशो न घटत इति चेत् तन्न कार्यकारणयोः सालक्षण्यनियमप्रतिषेधमात्रत्वात्। अस्माभिः पूर्वमभिहितस्य कार्यकारणयोः एकद्रव्यत्वं स्वीकृतमेव। एकमेव कारणावस्थं द्रव्यं कार्यावस्थां भजमानं सलक्षणावस्थामपि भजते विलक्षणावस्थामपि इत्यर्थः। अपीतौ तद्वत्प्रसङ्गार्थसमञ्जसम्। यदि ब्रह्मैव सर्वज्ञसत्यसङ्कल्पं निरतिशयानन्दम् अपहरपाप्मत्वादिस्वरूपं तद्विपरीतजगदवस्थां भजते तर्हि पिण्डत्वघटत्वावस्थमृद्रव्यवत् सर्वज्ञम् अपहरपाप्मत्वम् अज्ञत्वं कर्मवश्यत्वं च ब्रह्मणः प्रसज्येत इति विरुद्धार्थाभिधानात् वेदान्तवाक्यम् असमञ्जसं स्यात्। अपीतौ इति सृष्ट्यादेः प्रदर्शनार्थं जगतः ब्रह्मणि अपीतौ ब्रह्मणः उत्पत्तावपीत्यर्थः। अपीतिः अप्ययः न तु दृष्टान्तभावात्। न ब्रह्मणि अज्ञत्वादयः प्रसज्येरन् अतएव न वेदान्तानामसामञ्जस्यं। तु शब्दः प्रसक्तस्य असम्भावनीयतां द्योतयति। एकस्यैव अवस्थाद्वयान्वयेऽपि गुणदोषव्यवस्थायां दृष्टान्तसद्भावात्। यथा मनुष्यो जातो बालो युवा स्थविरो भवति इत्यत्र मनुष्यशरीरकस्य चेतनस्यैव सर्वावस्थान्वयेऽपि जन्म बालत्व युवत्व स्थविरत्वादीनि न आत्मनि संगच्छन्ते। तथा ज्ञानसुखादयश्च न शरीरे एवं चिरचिद्वस्तुशरीरकस्य परस्य ब्रह्मणः उभयावस्थान्वयेऽपि कर्मवश्यत्वज्ञानाज्ञत्वादयः शरीरभूतचिदचिद्वस्तुगताः। अपहरपाप्मत्वसर्वज्ञत्वादयः परमात्मनि आत्मभूते अवतिष्ठन्ते। सर्वावस्थस्य चिदचिद्वस्तुनः ब्रह्मशरीरत्वं ब्रह्मणश्च तदात्मत्वं यस्य पृथिवीशरीरं मिथ्याद्यन्तर्यामि ब्राह्मणादिषु अवगतमिति न कश्चिद् विरोधः। स्वपक्षदोषाश्च न केवलं ब्रह्मकारणवादस्य निर्दोषतया तत्समाश्रयणं प्रधानकारणवादे दोषाश्च एतत्परित्यज्य स एव समाश्रयणीयः। प्रधानकारणवादे हि निर्विकारस्य चिन्मात्रस्य पुरुषस्य प्रकृतिसन्निधानकृत तद्धर्माध्यासमूला जगत्प्रवृत्तिः अभ्युपगम्यते।
तत्र प्रकृतिसद्भावमात्रे सन्निधाने सति मुक्तस्यापि तद्धर्माध्यासप्रसङ्गः विकारविशेषे सति सन्निधाने कृत्स्नस्य विकारस्य अध्यासपूर्वकत्वात् न अध्यासस्य विकारो हेतुरिति विरुद्धार्थाभिधानात् असामञ्जस्य दोष इति न तत्पक्षसम्भवगन्धः तर्काप्रतिष्ठानादपि कपिलतन्त्रस्य तर्कमूलत्वेन शाक्यादितर्कप्रतिहततया अस्य तर्कस्य अप्रतिष्ठितत्वात् न तत्पक्षसम्भवः अन्यथानुमेयविधिचेदेमोऽप्यनिर्मोक्षप्रसङ्गः इतः पूर्वं विद्यमानैस्तर्कैः अप्रतिहतत्वं यथा सम्भवति तथा प्रधानकारणवादम् अनुमन्यामहे इति चेत् तथापि तर्काप्रतिष्ठानदोषादनिर्मोक्षप्रसङ्गः दुर्वारः त्वदधिक कुतर्ककुशलसद्भावसम्भवात् इति विलक्षणत्वाधिकरणम्। न विलक्षणत्वादस्य तथा त्वञ्च शब्दात् वेदान्तः जगत्कारणं ब्रवीति तच्च जगत्कारणं प्रधानं न जीवोऽपि न अपितु परमपुरुषः परं ब्रह्मैव इति उपपाद्यते। तत्र वेदान्तेषु जगत्कारणत्वेन रूपेण उपपाद्यमानं प्रधानं न भवति ब्रह्मैव इति वक्तव्यं चेत् ब्रह्म तु महाचेतनम् इति चेत् तस्मात् जायमानमपि जगत् चैतन्यरूपमेव भवेत्। चिदचिदात्मकस्य प्रपञ्चस्य सृष्टिः न भवेत्। यतोहि चेतनस्यैवोत्पत्तिः लोके दृष्टः। जीवान्तरस्योत्पत्तिर्भवति। अचेतनात् मृदादिद्रव्यात् अचेतनमेव घटादिकं जायते। मृदा घटः एवञ्च तन्तुना पटः इत्येव लोके आलोक्यते। पत्रैः पुस्तकं ग्रन्थः तत्रापि अचेतनपत्रेभ्यः अचेतनं पुस्तकं जायते। चेतनः जनकः मातापितरौ तस्मात् जायमानः पुत्रः अपि चेतनः एव भवति। अतः चेतनस्य अचेतनात् अचेतनस्य सृष्टिः एव लोके आलोकिता। चिदचिदात्मकप्रपञ्चः इत्येवं रूपेण उच्यते चेत् तस्मिन् प्रपञ्चे परिदृश्यमानं तु अचेतनजातमेव अधिकं लोके। अतः अचेतनजातस्य सृष्टिः अचेतनादेव भवति। अतः प्रधानकारणवादः न हि कथमपि तिरस्कर्तुं शक्यः। अतः प्रधानमेव कारणम् इति खलु वक्तव्यम् इति पुनरपि शङ्का जायते। अतः श्रुतौ जगत्कारणस्य प्रतिपादनं करोति। तत्तु जगत्कारणं किं ब्रह्म उत प्रधानम् इति संशयस्तु तदवस्थः एव भवति। यद्यपि संशयपरिहारार्थं प्रयासः कृतः, सांख्योक्तं तत्त्वं न भवति
एवञ्च योगोक्तं तत्त्वमपि तत् प्रधानं कारणं जगतः न भवति इत्युक्तं, परन्तु सामान्यरूपेण आलोकयामः चेत् अचिन्मिश्रस्य अस्य जगतः सृष्टिः अचित्तत्वादेव भवेत्। अचित्तत्वमेव परमाधिकं वर्तते, चेतनास्तु केचन एव भवन्ति। अतः अचेतनप्रायस्य अस्य प्रपञ्चस्य जगतः सृष्टिः परब्रह्मतत्त्वात् ईश्वरात् चेतनात् महाचेतनात् कथं भवितुमर्हति? अतः अचेतनमेव कारणमपि जगत्कारणमपि भवितुमर्हति खलु इति संशयितुः आशयः। तदाधारेण पूर्वपक्षं दर्शयति। अत्र अचेतनवस्तुना एव अचेतनं जायते, तर्हि अचेतनरूपेण स्थितः प्रधानेन कथं चिद्वस्तुः जायते? अतएव चिद्वस्तु न जायते इति तु न वदामः। चितः अपि कारणत्वम् उच्यतां नाम चिद्वस्तु जीवोऽपि भवितुमर्हति। जीवाज्जीवान्तरस्य सृष्टिः स तु अङ्गीक्रियते एव। जीवाज्जीवान्तरस्य सृष्टिर्यथा भवति तथा अचेतनादेव अचेतनस्य सृष्टिः। अन्ततो गत्वा ब्रह्मकारणवादः नाङ्गीकर्तुं शक्यः इत्येव विचारः। ब्रह्मकारणवादः किमर्थम् अङ्गीकर्तुं न शक्यः? केवलं ब्रह्मकारणवादः इत्यपि न, ईश्वरान्तर्यामिकजगत्कारणवादः अपि नाङ्गीकर्तुं शक्यः। ईश्वर अन्तर्यामिकमपि सृष्टं न भवति, सृष्टुं न शक्नोति। किमर्थमिति चेत् ईश्वर अन्तर्यामिकं वस्तु, परन्तु तस्मात् तदन्तर्यामिकमेव जायेत, नाम चेतनमेव जायेत। यदि ईश्वर एव तत्र वर्तते परन्तु चेतनो न जायते, अचेतनस्य सृष्टिर्भवति। यदि ईश्वर कारणीभूत मृदा घटः जायते तर्हि स च घटः अपि चेतनरूपेण भवेत्। चेतनरूपेण तु न भवति, यतोहि लोके सालक्षण्यं दृश्यते। सृष्टौ मत्तः चेतनविशेषः एव जायते। एवं नाम उपादानकारणरूपेण यद्भवति तत्र तन्तुभ्यः पटरूपः अचेतनविशेषः एव जायते। मातापितृभ्यां सलक्षणः जीवविशेषः एव जायते, चेतनविशेषः एव जायते। एवं रूपेण विद्यमानत्वात् अत्र यद् ब्रह्मकारणत्वम् उच्यते तत्र सालक्षण्यं न दृश्यते। सालक्षण्यं नाम समानता। चेतनाच्चेतनम् इत्येवं रूपेण समानतायाः अदर्शनात् विलक्षणत्वस्यैव दृश्यमानत्वात्, नाम चिदचिन्मिश्रस्यैव प्रपञ्चस्य सृष्टिः इत्येवं रूपेण दर्शनात् ब्रह्मकारणवादः इति स्पष्टरूपेण उपपादयितुं न शक्यते। यथा चेतनस्य कारणत्वम् इत्युच्यते तथा अचेतनस्यापि कारणत्वम् अनिवार्यम्। एवञ्च श्रुतिः अपि प्रधानकारणवादं न तिरस्करोति लोके सालक्षण्यदर्शनात्। अतः बहुत्र प्रधानस्य प्रकृतेः तस्य अचेतनस्य कारणत्वमेव उपपादयति। असदेवेदमग्रासीदित्यपि वदति श्रुतिरेव। इदम् असदेव आसीत्, नाम
अचेतनमेव आसीत्, असत्कल्पमेव आसीत्, तदेव आसीत्। अतः श्रुतौ स्पष्टरूपेण केवलं ब्रह्मकारणवादः इति वक्तुं न शक्यते। अतः स्पष्टयन्ति श्रुतिः किं प्रधानकारणवादं वक्ति उत ब्रह्मकारणवादम्? प्रधानपरत्वमेवेति पूर्वः पक्षः। कुतः? अज्ञत्वादिना जगतो विलक्षणत्वेन ब्रह्मकार्यत्व प्रतिपादन असंभवात् सालक्षण्येन प्रधानकार्यत्व प्रतिपादन परत्वस्य च संभवात्। परं ब्रह्म सर्वज्ञं, जगत् अज्ञं। जगति जीवो वा भवेत् अचेतनं वा भवेत्, उभयमपि अज्ञमेव। तर्हि सर्वज्ञात् अज्ञस्य सृष्टिः वैलक्षण्यमागतम्। ब्रह्मविलक्षणमेव ब्रह्मकार्यं भवति इति स्यात्। ब्रह्मविलक्षणमेव ब्रह्मकार्यं भवति इति प्रतिपादनं तु न योग्यं। ब्रह्म सलक्षणमेव ब्रह्मकार्यं भवेत्। यदि प्रधानं कारणम् इति वदामः तदानीं कारणमपि अज्ञं, कार्यमपि अज्ञं। जगत् जीवो वा भवेत् अचेतनं वा भवेत्, उभयमपि अज्ञमेव। एवञ्च अज्ञात् अज्ञस्यैव सृष्टिः, प्रधानात् जीव चिदचिन्मिश्रस्य प्रपञ्चस्य अज्ञस्य सृष्टिः, अल्पज्ञस्य सृष्टिः इति प्रधानकार्यत्वप्रतिपादनपरत्वस्य च संभवात् सालक्षण्यं तत्रैव वर्तते। ब्रह्मकारणत्वे तु वैलक्षण्यमेव भवति। अतः एतत् कारणं न भवति ब्रह्म इत्येवं प्राप्ते राद्धान्तस्तु कारणात् कार्यं सलक्षणमेव भवितव्यमिति न नियमः। वयं तु एवं रूपेण चिन्तयामः। ब्रह्मकारणं चेत् ब्रह्मरूपकारणात् सर्वज्ञमेव जगत् जायेत इति तु न, एवं तु न भवति। अज्ञमेव जगत्, वैलक्षण्यमेव वर्तते, सालक्षण्यं नास्ति। सालक्षण्यं नास्ति चेत् तत् कार्यं न भवति इति कथमुच्यते? लोकेपि कार्यकारणयोः सर्वत्रापि सालक्षण्यं न दृश्यते। यद्यपि कुत्रचित् मृद्भ्यः अचेतनेभ्यः घटरूपम् अचेतनमेव जायते, तन्तुभ्यः पटरूपः अचेतनः एव जायते इति तत्र तु सालक्षण्यं वर्तते। माक्षिकादिभ्यः कृम्यादीनां विलक्षणानाम् उत्पत्तिदर्शनात्। मक्षिका तस्मात् कृमिः जायते। मक्षिकादिभ्यः कृमेरुत्पत्तिः। माक्षिकादिभ्यः कृम्यादीनाम् उत्पत्तिः विलक्षणानामेव दृश्यते। मक्षिका तस्मात् कृम्याद्युत्पत्तिः भवति। वयमपि लोके वदामः खलु, मस्किटोस् इत्येवं रूपेण मक्षिकाः आयान्ति, तेषां स्पर्शेन तत्र कृम्यादिकं जायते, तत् पूर्णरूपेण कृमियुद्बद्धं भवति, कृमिभिः आवृतं भवति, तत् योग्यं न भवति इत्यादिना वदामः। मक्षिकादिनः कृमयः मक्षिकासदृशाः न भवन्ति, तच्चेतनाः, परन्तु तदपेक्षया भिन्नाः एव उत्पद्यन्ते। एवं तत्र किमस्ति,
गोमयात् वृश्चिकस्य उत्पत्तिः भवति। गोमयं तु साक्षात् अचेतनमेव, तस्मात् वृश्चिकोत्पत्तिर्भवति। एवं दधि तो क्षीरात् भवति, क्षीरात् दध्युत्पत्तियै वेलायां तत्र कृम्यादयः भवन्ति, अत एव दधि उत्पत्तिर्भवति। कृम्यादीनाम् उत्पत्तिः भवति चेत् कृमिस्तु चेतन एव। एवञ्च आतञ्चनेन कृम्यादीनाम् उत्पत्तिः दध्नि एव भवति। दधि तु अचेतनम्, अचेतनात् चेतनस्यैव उत्पत्तिः इत्यादिरूपेणापि दृष्टः। अतः सलक्षणः एव उत्पद्यते इति तु नास्त्येव। एकरीत्या तु आलोकयामः चेत् सृष्टौ विलक्षणमेव जायते, विलक्षणस्य उत्पत्त्या एव तस्य उत्पत्तिः इत्येवं रूपेणापि कीर्त्यते। अतः सलक्षणमेव उत्पन्नं भवेत् इति तु न नियमः। अतः ब्रह्मविलक्षणस्य जगतः तत्कार्यत्वं। ब्रह्म तु सर्वज्ञं, सर्वज्ञात् तस्मात् परब्रह्मतत्त्वात् तद्विलक्षणमेव जगत्, अज्ञं जगत् एतादृशं जायते चिदचिन्मिश्रम् इत्यर्थः। यद्यपि चेतनमेव ब्रह्म, तस्मात् चेतनाचेतनमिश्रं जगत् जायते। अतः विलक्षणस्यैव उत्पत्तिः अपि शक्यः। सूत्रार्थस्तु अज्ञत्वेन असुखित्वेन उपलब्धस्यास्य चिदचिन्मिश्रस्य जगतः। इदं जगत् अज्ञम् असुखि च, सुखमपि नास्ति एतत्र, सुखमिव भाति परन्तु असुखमेव। असुखित्वं वर्तते, अज्ञत्वं वर्तते जगदीतरे। एवं रूपेणैव चिदचिन्मिश्रं जगत् एतत्। तत् कस्मात् जायते इति चेत् सर्वज्ञात् जायते। सर्वज्ञं यद्वर्तते तत्र असुखस्य प्रसक्तिः एव नास्ति, हेयगुणसम्बन्धः एव नास्ति, सर्वदा सुखस्वरूपम्। अज्ञं सर्वज्ञं सुखस्वरूपं च परं ब्रह्म। तस्मात् असुखम् अज्ञं च जगत् जायते। एतत् सुखस्वरूपं परं ब्रह्म कीदृशम् इति चेत् हेयप्रत्यनीकं निरतिशय आनन्दं च एतत् तादृशात् परं ब्रह्मतत्त्वात् एव उपलभ्यते। अतः परब्रह्मणः जगदपेक्षया विलक्षणत्वेन जगतः ब्रह्मकार्यत्वप्रतिपादनं वेदान्तानां न सम्भवति। ब्रह्मणः विलक्षणत्वेन जगतः ब्रह्मकार्यत्वप्रतिपादनं वेदान्तानां न सम्भवति। अतः इदं यत् वर्तते तथा त्वम् अदवदि विलक्षणत्वेन जगतः ब्रह्मकार्यत्वप्रतिपादनं वेदान्तानां न सम्भवति। हेयप्रत्यनीकं एतत् परं ब्रह्म। इदं जगत्तु असुखम्, इदं जगत्तु अज्ञम्, अतः सर्वथा विलक्षणं। विलक्षणं एतत् ब्रह्मकार्यत्वप्रतिपादनं, अतः वेदान्तानां तत् सम्भवति। तथा त्वं विलक्षणत्वं च शब्दात् अवगम्यते। तर्हि एतद् विलक्षणत्वं कथम् अवगम्यते? ब्रह्म अपेक्षया जगत् विलक्षणमिति चेत् ब्रह्म अपेक्षया कारणापेक्षया जगदिदं असुखी, जगदिदं सम्पूर्णरूपेण कीदृशम् अज्ञम् इत्येतत् कथम् अवगम्यते इति चेत् तत्तु शब्दात् अवगम्यते। कार्यकारणयोः अनयोः द्वयोः ब्रह्मजगतोः वैलक्षण्यं शब्दादेव अवगम्यते, श्रुतिभ्यः एव अवगम्यते। श्रुतिरेव तत्र प्रमाणं, न केवलं प्रत्यक्षाद्युपलब्ध्या विज्ञानञ्च अविज्ञानञ्च स्पष्टरूपेण श्रुतिरेव वक्ति। विज्ञानम् अविज्ञानम् उभयरूपं भवति इदं जगत्।
एवञ्च जगतीतले योऽयं जीवः वर्तते सः यद्यपि परमपुरुषेण सहैव वर्तते, अन्तर्यामिरूपेण परमात्मा अत्रैव वर्तते, अनेन जीवेन सह आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति परमपुरुषस्य प्रतिज्ञावचनानुगुणं जीवेन सहैव एषः अन्तः प्रविशति, अत्रैव वर्तते, द्वावपि स्तः, परन्तु एकः शोचति मुह्यमानः, अपरः आनन्देन अत्र तिष्ठति। स्पष्टरूपेण वदति, अनीशया शोचति मुह्यमानः, एषः ईशो भूत्वा आनन्देन भवति, स तु जीवः अनीशो भूत्वा मुह्यमानः भवति। अतः अनीशश्चात्मा बध्यते भोक्तृभावात्। एषः भोक्ता जीवः एतस्मिन् शरीरे, किञ्च ईशः न। आत्मा जीवः अनीशः सन् भोक्तृभावात् एतस्मिन् शरीरे बन्धितो भवति, बद्धो भवति। परन्तु परमात्मा साक्षी चेता इत्येवं रूपेण एक एव सः आनन्देन अत्रैव अवतिष्ठते। अतः स्पष्टरूपेण उपपादनं करोति, इदं जगत् असुखं, जगत् सर्वथा विलक्षणं, तत् तस्मादेव उत्पन्नं भवति। स्पष्टतया अन्यदपि पश्यन्तु। आपो वा अकामयन्त अस्ति खलु, एतत्तु समीचीनम्। अचेतनाच्चेतनस्य सृष्टिः इत्येवं रूपेण उच्यते कुत्रचित्, कुत्रचित् चेतनात् अचेतनस्य सृष्टिः, जगत्सृष्टिः भवति। ईशः, तस्मात् आकाशः, आकाशात् वायुः, वायोः अग्निः, अग्नेः आपः इत्यादि उच्यते। तत्र सर्वत्रापि सृष्टिः अचेतनादेव क्रमेण उत्पद्यमानं भवति। अतः सर्वत्रापि विलक्षणत्वमेव दृश्यते इति ज्ञायते। परन्तु मध्ये श्रुतौ एव अचेतनेष्वपि चैतन्यभावः उच्यमानः इव अपि भाति। यथा आपो वा अकामयन्त तं पृथिवी अब्रवीत्। आपः नाम जलम्, अकामयन्त इति वदति, कामना इच्छाम् अकुरुत। तर्हि चैतन्यभावः एव खलु तत्रापि अस्ति। अतः अचेतनमपि अचेतनमिति न, चेतनमेव खलु उच्यते। चेतनवदेव तं पृथिवी अब्रवीत् इत्यस्ति। तत्र सर्वत्रापि पृथिव्यादेरपि ज्ञानकार्यं व्यपदिश्यते। अतः पृथिवी अपि चेतनः, जलमपि चेतनः, चेतनादेव चेतनस्य सृष्टिः इति खलु वक्तुम् उच्यते। सालक्षण्यं वर्तते खलु इति कदाचित् पुनरपि आशंका जायेत। अतः वक्ति, तस्मात् अविज्ञानञ्च इत्येतदन्यपरम्। परन्तु कुत्रचित् एतेषां जलादीनां विज्ञानं नास्ति इति वदति। यदि पृथिवी अब्रवीत् आपः यद् अकामयन्त इत्यादि वाक्यं प्रधानरूपेण भवति, तदानीम् अविज्ञानञ्च इत्यादि वाक्यं विज्ञानञ्च विज्ञानञ्च इति भवति खलु। जगतीतले विज्ञानञ्च अविज्ञानञ्च भवति इति। अविज्ञानं नास्त्येव, पृथिवी अपि ज्ञानमेव, ज्ञानवदेव, ज्ञानविशिष्टमेव, आपः अपि विज्ञानमेव।
तो विज्ञानम् अविज्ञानं च इति कथमुक्तमिति चेत् अविज्ञानमिति उक्तं परन्तु तत् अविज्ञानं न। अतः तद्वाक्यस्य अविज्ञानम् इत्यस्य अन्यरूपेण व्याख्यानमेव कर्तव्यम्, एतत् परमिति न वक्तव्यम्। यतोहि पृथिव्यब्रवीदित्यस्ति, आपो अजायन्त इत्येवं रूपेण वदति, अकामयन्त इत्येवं रूपेण वक्ति। अतः चैतन्यविशिष्टमेव एतेषामपि ग्रहणं श्रुतौ क्रियते। अतः सलक्षणस्यैव सलक्षणस्य सृष्टिः इति भवति खलु। अचेतनात् चेतनस्य सृष्टिः इति न भवति खलु, चेतनादेव चेतनस्य सृष्टिः। इदमपि चेतनमेव। ब्रह्मकार्यभूतं जलं ब्रह्मकार्यभूता पृथिवी अब्रवीत्। ब्रह्मकार्यभूताः आपः अकामयन्त। ब्रह्मापि चेतनम्, एवं जलमपि चेतनमेव अभूत्। ज्ञानमेव वर्तते तत्र, अज्ञत्वं नास्ति। अज्ञस्य सृष्टिः इति न भवति, ज्ञस्यैव सृष्टिः। ज्ञः अतः एव खलु वक्ति, अन्यथा कथं वक्ति। जानाति इच्छति वदति, अन्यथा कथं वदति, वक्तुं शक्नोति। अतः सृष्टौ अपि सालक्षण्यमेव वर्तते इति पुनरपि मनसि विचिन्तनं भवेत्। अतः वक्ति श्रुतौ आपः अकामयन्त पृथिवी अब्रवीत् इत्यादि यत् वचनं वर्तते, तद्वचनेन जलम् इच्छामकुरुत पृथिवी वाग्व्यवहारमकरोत् इत्येवं रूपेण न अङ्गीकार्यं, न स्वीकार्यं। कदापि पृथिवीतत्त्वेन वार्तालापः वाग्व्यवहारः न भवति। अप्तत्वेन अकामयन्त इच्छामकुरुत इति इच्छाशक्तिः तस्मिन् वर्तते इति न भवितुमर्हति। पृथिवी अब्रवीदिति चेत् पृथिव्यभिमानी देवता अब्रवीदित्यर्थः। आपो अकामयन्त इति चेत् अबभिमानी जलाभिमानी देवताः अकामयन्त इत्यर्थः। तत्र पृथिवी शब्दः पृथिव्यभिमानी देवतापरः, अपशब्दः अबभिमानी देवतापरः इति समाधानं वक्ति सूत्रकारः। अभिमानी व्यपदेशस्तु तु शब्दः चोद्यं व्यावर्तयति। योऽयमाक्षेपः पृथिव्यामपि चैतन्यं वर्तते जलेऽपि चैतन्यं वर्तते इति स च आक्षेपः तिरस्कृतः। कुतः? अभिमानी व्यपदेशस्तु पृथिव्याद्यभिमानी देवतानाम् अयं व्यपदेशः कुतः अवगम्यते? विशेषानुगतिभ्यां। विशेषः विशेषणं, तस्य अनुगतिः अनुसन्धानं, विशेषणेन सहैव तत्र उपपादनं वर्तते। कथं? हन्ताहमिमास्तिस्रो देवताः इति वक्ति। इमाः तिस्रो देवताः पृथिवी जलं तेजः एतेषां त्रयाणाम् अभिमानी देवताः तिस्रो देवताः इति पृथिव्यादेः देवताशब्देन विशेषणं। पृथिव्यादित्रयस्य देवताशब्देन विशेषणं कृत्वा तस्य अनुगतिः उच्यते। सर्वाः वै देवताः अहगुं श्रेयसे विवदमानाः इति वागादिप्राणपर्यन्तस्य तथा अनुगतिः। सर्वाः वै देवताः अहगुं श्रेयसे व्यूधिरे। अहं श्रेयः अन्यत्रापि दृश्यते। एते इन्द्रियाद्यभिमानी देवताः प्राणपर्यन्ताः। चक्षुरभिमानी देवता,
घ्राणाभिमानी देवता, श्रोत्राभिमानी देवता, त्वगभिमानी देवता, मनोभिमानी देवता, प्राणः मुख्य प्राणः तदभिमानी देवता इति इमाः देवताः सर्वाः अपि अहं श्रेयः अहं श्रेयः अहं श्रेयः इति परस्परं विवदमानाः अभवन्। यथा इदानीन्तने काले राजकीयधुरन्धराः कुत्रचित् मठाधिपतयः अपि अहं श्रेयः इत्येवं रूपेण विवदमानाः भवन्ति, विवादं कुर्वन्ति अहं श्रेयः इति। एवं इमाः अपि इन्द्रियादयः इन्द्रिय अभिमानी देवताः अहं श्रेयसे व्यूदिने इति परस्परं विवदमानाः भवन्निति तदभिमानी देवतास्वेव प्रयोगः। अपरत्रापि एकत्र विशेषणम् एवञ्च अनुगतिः अपि दृश्यते। अनुसृत्य गतिः अनुगतिः कुत्र? अग्न्यादीनां वागाद्यनुप्रवेशः। अग्निः इत्यादि देवतानामेव वागादि इन्द्रियेषु अभिमानी देवतारूपेण अनुप्रवेशः श्रुतिरेव वक्ति। कुत्र? अग्निर्वाग्भूत्वा मुखं प्राविशत्। अग्निः अग्निदेवता एव वाक्स्वरूपमवाप्य मुखरूपम् इन्द्रियं प्राविशत्। आदित्यश्चक्षुर्भूत्वा श्रोत्रचक्षुषो आचक्षुर्भूत्वा अक्षिणी प्राविशत्। अक्षिद्वये आदित्यः वर्तते, सः चक्षुस्वरूपम् अवाप्य प्राविशत्। वायुः प्राणो भूत्वा श्रोत्रगुं प्राविशत्। वायुः श्रोत्रस्य प्रवेशमकरोत्। वायुरूपः देवता एव। अतः अक्षिः इत्युच्यते चेत् तत्र अभिमानी देवता आदित्यः। श्रोत्रम् इत्युच्यते चेत् तत्र अभिमानी देवता वायुः। वाक् इत्युच्यते चेत् तत्र अभिमानी देवता अग्निः इति अभिमानी देवतानामेव तत्र तत्र इन्द्रियादिषु अनुप्रवेशः अपि श्रुतौ उच्यते। अतः तत्र सर्वत्रापि पृथिवी जलम् इत्यादिषु अभिमानी देवतानामेव कथनं भवति। अतः आपो अकामयन्ता इति चेत् अभिमानी देवता वागभिमानी अबभिमानी देवताः अकामयन्ता। पृथिवी अब्रवीत् चेत् पृथिवी अभिमानी देवता अब्रवीत् इत्यर्थः। अतः स्पष्टयति विशेष अनुगतिभ्यामपि इदं ज्ञायते अयं व्यपदेशः अभिमानी देवतानामेव व्यपदेशः। अभिमानी देवतानामेव व्यपदेशः इत्येतस्मिन् विषये एतत्तु एकं प्रमाणं। तद्विना दृश्यते तु किं दृश्यते? मक्षिकादिभ्यः विलक्षणानां कृम्यादीनाम् उत्पत्तिः दृश्यते। माक्षिकादिभ्यः मक्षिकायाः इदं माक्षिकं माक्षिकात् जातम् उत्पन्नं माक्षिकभिः मक्षिकादिभिः यत् विसृष्टम् अमेध्यरूपेण तस्मात् कृम्यादीनाम् उत्पत्तिर्भवति। अचेतनात् चेतनस्य उत्पत्तिः, चेतनात् अचेतनस्य उत्पत्तिः तदपि लोके वर्तते, दृश्यते। गोमयात् वृश्चिकस्य उत्पत्तिः। एवं रूपेण लोकेऽपि विलक्षणस्य सृष्टिः दृश्यते। अतः श्रुतौ अपि विलक्षणस्य सृष्टिः एव उच्यते। सलक्षणमेव भवेत् इति न नियमः। असदिति चेत् न
प्रतिषेधमात्रत्वात्। यदि कार्यस्य कारणात् विलक्षणद्रव्यत्वम् अभ्युपगम्यते तर्हि कारणे कार्यं न सद्भवतीति असत्कार्यवादः अभ्युपगमः स्यात्। तथा सति सर्वं खल्विदं ब्रह्म इति सामानाधिकरण्यव्यपदेशो न घटते। कार्यस्य कारणात् विलक्षणद्रव्यत्वम् अभ्युपगम्यते। कार्यं तु कारणात् विलक्षणं, कार्यात् कारणात् विलक्षणमेव कार्यं भवति इति चेत् तर्हि कारणे कार्यं न भवति। कारणात् विलक्षणमेव कार्यं भवति तर्हि कारणे कार्यं न भवति। तिले तैलं न भवति तथापि तैलम् उत्पद्यते इत्यर्थः। एवम् असत्कार्यवादः स्यात् खलु। वयं तु सत्कार्यवादिनः। अस्ति अतः उत्पद्यते। कारणे कार्यं वर्तते तस्मादेव जायते। अतएव कारणं सूक्ष्मं ब्रह्म, चिदचिद्विशिष्टं सूक्ष्मं ब्रह्म, तस्मात् कार्यं स्थूलं चिदचिद्विशिष्टं ब्रह्मैव जगदाकारेण भवति इति सत्कार्यवादः एव अस्माभिः अङ्गीक्रियते। यदि कारणात् कार्यं विलक्षणं भवति तर्हि कारणे अविद्यमानमेव कार्यं जायते इति खलु भवति। असत्कार्यवादः एव खलु भवति। एवञ्चेत् सर्वं खल्विदं ब्रह्म इत्याकारकं वाक्यमपि विरुद्धं भवति। इदं ब्रह्म जगत् सर्वमपि ब्रह्म इति वक्तव्यं। कदा? सत्कार्यवादस्य अङ्गीकारे। कारणात् कार्यस्य प्रपञ्चस्य उत्पत्तिः, कारणेपि कारणमपि ब्रह्मैव, अतः कार्यमपि ब्रह्मैव। कारणं तु सूक्ष्मचिरचिद्विशिष्टं ब्रह्म, कार्यं तु स्थूलचिरचिद्विशिष्टं ब्रह्म। सूक्ष्मचिरचिद्विशिष्टं ब्रह्म परस्तात् स्थूलचिरचिद्विशिष्टं ब्रह्म जायते। चिदचिद्वैशिष्ट्यं कारणेपि आसीदेव। अतः सत्कार्यवादः इत्याकारकः यः पक्षः वर्तते, यः सिद्धान्तः वर्तते, सः विरुध्यते खलु। अतः उपपादयति सर्वं खल्विदं ब्रह्म इति सामानाधिकरण्यं व्यपदेशो न घटते इति चेत् तन्न कार्यकारणयोः सालक्षण्यनियमप्रतिषेधमात्रत्वात्। कारणे कार्यं न भवति इति वयं न वदामः। केवलं कार्यकारणयोः यत् सालक्षण्य उच्यते तस्यैव प्रतिषेधं कुर्मः। भवतां विचारः कः? सालक्षण्य अभावात् ब्रह्म कार्यं न कारणं न भवति इति। सालक्षण्यस्य अपेक्षा नास्ति, अतः ब्रह्म कारणं भवत्येव इति विचारः। सालक्षण्यस्य विरोधेन सत्कार्यवादः विरुद्धो भवति इति तु नास्ति। समानं न भवति इत्येव अस्माकं विचारः। नाम कोऽर्थः? यद् ब्रह्म वर्तते तस्मात् जायमानं जगत् ब्रह्मवत् सर्वज्ञमेव भवेत्, सुखस्वरूपमेव भवेत् इति तु न। सलक्षणतायाः एव अस्माभिः विरोधः क्रियते, न तु अनयोः द्वयोः सत्कार्यवादविषये विरोधः क्रियते। ब्रह्मणि अविद्यमानं जगत् जायते इति तु वयं न वदामः। ब्रह्मणि विद्यमानमेव जगत् जायते। ब्रह्मणि विद्यमानमेव जगत् जायते, अतः सलक्षणता भवेत् इति तु न नियमः। अतः वदति कार्यकारणयोः
सालक्षण्यनियमः एव अस्माभिः प्रतिषिध्यते। अस्माभिः पूर्वम् अभिहितस्य कार्यकारणयोः एकद्रव्यत्वं स्वीकृतमेव। कार्यं कारणञ्च उभयमपि एकमेव द्रव्यं, भिन्नं द्रव्यं न। तदपि ब्रह्म, इदमपि ब्रह्म। तत् कारणरूपं ब्रह्म, एतत् कार्यरूपं ब्रह्म। तत् सूक्ष्मरूपं ब्रह्म, एतत् विस्तृतरूपं ब्रह्म। एतदपि चिदचिच्छरीरकम्, एतदपि चिदचिच्छरीरकं। तत् सूक्ष्मचिदचिच्छरीरकं कारणं, जगत् स्थूलचिदचिच्छरीरकं कारणम् इति। तत्रापि चिदचिदंशयोः सत्त्वम् अङ्गीक्रियते, कार्येपि चिदचिदंशयोः सत्त्वम् अङ्गीक्रियते। उभयत्र केवलं सूक्ष्मत्व स्थूलत्वरूपेणैव भेदः। अतः स्पष्टयति अत्र एकमेव कारणावस्थं द्रव्यं कार्यावस्थां भजमानं। कारणावस्थं ब्रह्म कार्यावस्थां भजते, प्राप्नोति। अयं भजमानं सलक्षणावस्थामपि भजते। सलक्षण अवस्थामपि भजते, विलक्षण अवस्थामपि भजते। सलक्षण्यमपि सालक्षण्यमपि तत्र भवति, वैलक्षण्यमपि भवति। तत्र चित्वांशेन सालक्षण्यम्, अचित्वांशेन वैलक्षण्यम् इत्येवं रूपेणापि भाति। अतः सालक्षण्यं जगत् कार्यावस्थां भजते इत्येतदेव। नाम कारणं ब्रह्म जगद्रूपकार्यावस्थां भजते इत्येतदेव अस्माभिः उपपादितं। तत्र कुत्रापि कारणात् विलक्षणद्रव्यत्वं तु कार्यस्य अभ्युपगम्यते एव इत्यर्थः। पश्यतु, विलक्षण अवस्थामपि इत्यर्थः। अपीतौ तद्वत् प्रसंगारसमञ्जसम्। यदि ब्रह्मैव सर्वज्ञं सत्यसङ्कल्पं निरतिशयानन्दम् अपहरपाप्मत्वादिस्वरूपं जगदवस्थां भजते, तर्हि पिण्डत्वघटत्वावस्थवद्रव्यवत् सर्वज्ञत्वम् अपहरपाप्मत्वम् अज्ञत्वं कर्मवश्यत्वं च ब्रह्मणः प्रसज्येत इति विरुद्धार्थाभिधानात् वेदान्तवाक्यम् असमञ्जसं स्यात्। अपीतौ इति सृष्ट्यादेः प्रदर्शनार्थं जगतः ब्रह्मणि अपीतौ ब्रह्मणः उत्पत्तौ अपि इत्यर्थः। अपीतिः अप्ययः। यदि कार्यकारणयोः सालक्षण्यनियमः एव प्रतिषिध्यते इति नाङ्गीक्रियते। उभयोः कार्यकारणयोः जगद्ब्रह्मणोः वैलक्षण्यं शक्यम् इति नाङ्गीक्रियते, तर्हि वेदान्तवाक्यमेव असमञ्जसं स्यात्। कदा? अपीतौ। अपीतौ इति चेत् लये इत्यर्थः। लये सृष्टौ च। अतः स्पष्टयति अपीतौ इति सृष्ट्यादेः प्रदर्शनार्थं जगतः ब्रह्मणि अपीतौ। जगतः ब्रह्मणः परस्तात् उत्पत्तावपि। अपीतौ उत्पत्तावपि असामञ्जस्यं स्यात्, असमञ्जसता भवेत् इत्यर्थः। कथं? ब्रह्मैव
सर्वज्ञं सत्यसङ्कल्पं निरतिशयानन्दम् अपहरपापत्वादिस्वरूपं तद्विपरीतजगदवस्थां भजते। ब्रह्मैव जगदवस्थां भजते। तद्ब्रह्म कीदृशं? निरतिशय आनन्दं हेयप्रत्यनीकं तदेव अपहरपापत्वादिरूपं सत्यसङ्कल्पं ब्रह्म तत् जगदवस्थां भजते। यदि ब्रह्मैव जगदवस्थां भजते तर्हि पिण्डत्वघटत्वाद्यवस्था अवस्था मृद्द्रव्यवत्। पश्यतु, पिण्डत्वावस्थातः पिण्डत्वावस्थं मृद्द्रव्यं तदेव घटावस्थां प्राप्नोति। पिण्डत्वावस्थायां मृद्द्रव्ये जलाहरणशक्तिः न भवति। घटावस्थायां तदेव मृत्पिण्डं घटरूपेण आविर्भूतं भवति, तदानीं जलाहरणशक्तिर्भवति। तन्तुवस्थायां शरीर आच्छादनशक्तिर्न भवति। पटावस्थायां शरीर आच्छादनशक्तिरायाति। अन्यथा तन्तुसमूहमेव स्वीकृत्य आच्छादनं कुर्युः, न कुर्वन्ति। पटरूपकार्यमेव आश्रित्य कुर्वन्ति। पिण्डत्वघटत्वावस्था मृद्द्रव्यवत् सर्वज्ञत्वम् अपहरपाप्मत्वम् अज्ञत्वं कर्मवश्यत्वं च ब्रह्मणः प्रसज्येत। इदं परं ब्रह्म तस्मात् कार्यं जायते, कार्ये यद्दृश्यते तदेव कारणेऽपि स्यादिति चेत् कार्यं जगत् जगत् घटपटादिरूपेण विद्यमानं ब्रह्म तु सर्वज्ञं सर्वज्ञत्वम् अपहरपाप्मत्वम् अज्ञत्वं कर्मवश्यत्वं च अज्ञत्वं कर्मवश्यत्वं च ब्रह्मणः प्रसज्येत। ब्रह्मणि अज्ञत्वमपि आगच्छेत्, यतोहि जगत् अज्ञरूपेण वर्तते। ब्रह्मणि अपि कर्मवश्यत्वम् आगच्छेत्। कुतः? कर्मवश्यत्वं जगति तदेव वर्तते, अस्मासु सर्वास्वपि सर्वेष्वपि। यथा ब्रह्मणि सर्वज्ञत्वम् अपहरपाप्म्यत्वं वर्तते तथा अज्ञत्वं कर्मवश्यत्वमपि तत्र स्यात्। यदि जगद्ब्रह्मणोः सालक्षण्यम् इत्येवं रूपेण उच्यते तदा अतः विलक्षणयोरपि कार्यकारणभावः शक्यते। कार्यकारणयोः सालक्षण्यमेव भवेदिति तु न नियमः। यदि सालक्षण्यमिति वदति तर्हि ब्रह्मणि सर्वज्ञे सर्वशक्ते सत्यसङ्कल्पे जगति परिदृश्यमानम् अज्ञत्वम् अल्पत्वम् असुखित्वम् एवं कर्मवश्यत्वं सर्वमपि प्रसज्येत। विरुद्धार्थ अभिधानात् तदानीं वेदान्तवाक्यमेव असमञ्जसं भवति, योग्यं न भवति। सलक्षणयोरेव कार्यकारणभावः इति भवति चेत् वेदान्तवाक्यमपि सर्वथा असमञ्जसं भवति। वेदान्तः अयम् ईश्वरात् जगत्सृष्टिं वदति, सर्वज्ञात् सर्वस्मात् सत्यसङ्कल्पात् अज्ञस्य असुखित्वेन रूपेण विद्यमानस्य कर्मवश्यत्वस्य जगतः सृष्टिं वदति। तत् सर्वथा असमञ्जसं, योग्यं नास्ति, समञ्जसं नास्ति इत्येवं रूपेण लोके भवेत्। शास्त्रमेव असमञ्जसं भवेत्। अतः कार्यकारणयोः सालक्षण्यं सर्वथा सालक्षण्यं
नाङ्गीकर्तव्यमेव एवं तु न भवेदेव एतद् लोकेऽपि दृश्यते शास्त्रमपि ब्रवीति अतः सृष्टौ एवञ्च लये उभयत्रापि असमञ्जसता भवति लयोऽपि भवति खलु लयः कस्य जगतः कीदृशस्य जगतः असर्वज्ञस्य अज्ञस्य कर्मवश्यस्य जगतः कुत्र लयः ब्रह्मणि लयः कीदृशे ब्रह्मणि लयः सत्यसङ्कल्पे अपहतपाप्मत्वे सर्वज्ञे परे ब्रह्मणि लयः तदपि असमञ्जसं भवति सृष्टिरपि असमञ्जसं लयः अपि असमञ्जसम् इत्येवं रूपेण स्यात् अपीतौ लये उपलक्षणविधया उत्पत्तौ अपीतौ उत्पत्तौ च तद्वदेव प्रसङ्गः सालक्षण्यप्रसङ्गः तदानीं वेदान्तवाक्यम् असमञ्जसम् सर्वज्ञात् सत्यसङ्कल्पात् परमपुरुषस्य परब्रह्मणः परस्तात् अज्ञस्य कर्मवश्यस्य असुखिनः जगतः सृष्टिः इत्याकारक यत् उत्पत्त्यादिकं वर्तते वेदान्तवाक्योदितं लयादिकं वर्तते वेदान्तवाक्योदितं तत्सर्वमपि असमञ्जसं स्यात् न तु दृष्टान्तभावात् न ब्रह्मणि अज्ञत्वादयः प्रसज्येरन् न तु सर्वथा अज्ञत्वादिकं ब्रह्मणि न भवत्येव कर्मवश्यत्वमपि न भवत्येव अत एव वेदान्तवाक्यानाम् असामञ्जस्यं नास्ति तु शब्दः प्रसक्तस्य असम्भवनीयतां द्योतयति कथम् एकस्यैव अवस्थाद्वयान्वयेऽपि एकस्यैव परब्रह्मतत्त्वस्य कारणावस्था एवञ्च कार्यावस्था इति अवस्थाद्वय अन्वयेऽपि गुणदोषव्यवस्थायाः दृष्टान्तभावात् तत्र असामञ्जस्य प्रसक्तिः न भवति कुतः दृष्टान्तभावात् अज्ञत्वादिकं ब्रह्मणि न भवत्येव ब्रह्म जगतोः जगद्ब्रह्मणोः असामञ्जस्यम् असमञ्जसता ब्रह्मणि असमञ्जसता अज्ञत्वादिप्रसक्तिः कर्मवश्यत्वादिप्रसक्तिः न भवति कथं दृष्टान्तभावात् गुणदोषव्यवस्थायां दृष्टान्तभावात् दृष्टान्तस्य विद्यमानत्वात् कोऽयं दृष्टान्तः मनुष्यो जातः बालो युवा स्थविरो भवति मनुष्यः जीवः मनुष्यः जातः सः बालो भवति वृद्धो भवति युवा भवति स्थविरो भवति मृतो भवति एवम् अवस्थाद्यन्वयः भवति तत्र दोषादयः विकारादयः शरीरे भवन्ति स च जीवः निर्विकारः भवति एवमेव तस्मिन् भौतिक मनुष्यस्थाविरबाल्यादिविकाराः न भवन्ति शरीरे एव प्रसज्यन्ते एते विकाराः स्पष्टयन्ति मनुष्यशरीरकस्य चेतनस्यैव सर्वावस्थान्वयेऽपि जन्म बालत्व युवत्व स्थविरत्वादीनि न आत्मनि संगच्छन्ते तथा ज्ञानसुखादयश्च न शरीरे एवं चिदचिद्वस्तु शरीरकस्य परस्य ब्रह्मणः ज्ञानसुखादिकं तु विकारादिकं भवति तत्तु शरीरे न भवति एवं भौतिकविकारादिकम् आत्मनि न भवति इत्येव व्यवस्था ज्ञानसुखादयश्च न शरीरे एवं चिदचिद्वस्तु शरीरकस्य परस्य ब्रह्मणः इदं परं ब्रह्म चिदचिद्वस्तुशरीरकं चिदचिद्वस्तुशरीरं चित् अचित् इति उभयमपि शरीरं यस्य
सः चिदचिद्वस्तुशरीरः परमात्मा कारणावस्थायामपि कार्यावस्थायामपि सूक्ष्मावस्थायामपि स्थूलावस्थायामपि लयावस्थायामपि कार्यावस्थायामपि सृष्ट्यवस्थायामपि इत्यर्थः। ब्रह्मणः कार्यकारण उभयावस्थान्वयेऽपि कारणावस्थान्वयः कार्यावस्थान्वयः इति उभयावस्थान्वयेऽपि कर्मवश्यत्व अज्ञत्वादयः कुत्र भवन्ति? कर्मवश्यत्व अज्ञत्वादयः शरीरैकदेशे चेतने भवति, जीवे भवति। यदि शरीरभूत चिदचिद्वस्तुगताः कर्मवश्यत्वम् एवञ्च अज्ञत्वम् इत्यादिकं निखिलमपि शरीरे भवति। अपहतपात्मत्व सर्वज्ञत्वादयः शरीरिणि आत्मभूते परमात्मनि अवतिष्ठन्ते। अतः सर्वावस्थस्य चिदचिद्वस्तुनः कारणावस्थस्य कार्यावस्थस्य च चिदचिद्वस्तुनः ब्रह्म शरीरत्वं ब्रह्मणश्च तादृश शरीर आत्मत्वं चिदचिद्वस्तु रूप शरीर आत्मत्वं च कुत्र प्रोक्तं? श्रुतौ एव उपपादितं यस्य पृथिवी शरीरम् इत्यादीनि सुबालोपनिषद्वाक्यानि अंतर्यामि ब्राह्मणोक्तानि वाक्यानि इत्याद्यन्तर्यामि ब्राह्मणादिषु यस्य पृथिवी शरीरं यस्य आपश्शरीरम् इति अत्र तत्र च पुनः पृथिवी यः पृथिव्यां तिष्ठन् यः पृथिव्यान्तरः यं पृथिवी न वेद यस्य पृथिवी शरीरं सते आत्मा अंतर्याम्यमृतः इत्यादि ब्राह्मणादिषु च अवगतमिति स्पष्टरूपेण अवगतं ज्ञातमिति न कश्चित् विरोधः। अतः विरोधः एव अत्र न भवितुमर्हति। तदेव उपपादितं दृष्टान्तभावात् दृष्टान्तस्य असकृत् अत्र उपपादनात् इत्यर्थः। यस्य पृथिव्या यं पृथिवी न वेद इत्यादि यस्य आपश्शरीरं यस्य मृत्युशरीरं यस्य विज्ञानं शरीरं यस्य आत्मा जीवः शरीरम् इत्यादि रूपेण उपपादयति खलु। अधिकादधिकस्य दृष्टान्तस्य तत्र सद्भावात् न केवलं तावदेव स्वपक्षे दोषाच्च सालक्षण्यं भवेत् इति उच्यते चेत् तत्र स्वपक्षे अतः श्रुतिः प्रधानकारणवादमेव कथयेत् इति उच्यते चेत् तत्र दोषोऽपि भवति। न केवलं ब्रह्मकारणवादस्य निर्दोषतया तत्समाश्रेणीयं प्रधानकारणवादे दोषोऽपि वर्तते। दोषाच्च एतत् परित्यज्य स एव समाश्रेणीयः। कोऽयं दोषः वक्ति? प्रधानकारणवादे हि निर्विकारस्य चिन्मात्रस्य पुरुषस्य प्रकृतिसन्निधानकृत तद्धर्माध्यासमूलात् जगत्प्रवृत्तिः अभ्युपगम्यते। तत्र प्रकृतिसद्भावमात्रे सन्निधाने सति मुक्तस्यापि तद्धर्माध्यासप्रसङ्गः विकारविशेषे सति सन्निधाने कृत्स्नस्य विकारस्य अध्यासपूर्वकत्वात् न अध्यासस्य विकारो हेतुरिति विरुद्धार्थाभिधानात् असामञ्जस्य दोषः। प्रधानकारणवादे विरुद्धार्थाभिधानात् असामञ्जस्य दोषः स्वपक्षे दोषोऽपि भवति, प्रधानकारणवादे दोषोऽपि भवति। प्रधानकारणवादे किं भवति? को दोषः? निर्विकारस्य चिन्मात्रस्य पुरुषस्य